ಓ ನಮ ಶೇಯ ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ವ್ರತ ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ವ್ರತ ಪೂಜೆಯನ್ನು ಬೆಳಗಿನ ಜಾವ ಮೂರರಿಂದ ಹತ್ತು ಗಂಟೆಯ ಸಮಯದೊಳಗಡೆ ಮಾಡಿ ಮುಗಿಸಬೇಕು ಗೌರಿ ದೇವಿಯನ್ನು ಮೂರು ದಿನ ಅಥವಾ ಐದು ದಿನ ಅಥವಾ ಏಳು ದಿನ ಅಥವಾ ಒಂಬತ್ತು ಅಥವಾ ಹತ್ತು ದಿನಗಳು ಇಟ್ಟು ಪೂಜಿಸಬಹುದು ಗೌರಿ ದೇವಿಯನ್ನು ತಯಾರಿಸುವ ವಿಧಾನ ಅರಿಶಿನ ಮೈದಾ ಹಾಲು ನೀರು ಮೊದಲಿಗೆ ಎಷ್ಟು ಬೇಕೋ ಅಷ್ಟು ಪ್ರಮಾಣದಲ್ಲಿ ಅರಿಶಿನ ಹುಡಿಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅದಕ್ಕೆ ಸ್ವಲ್ಪ ಮೈದಾ ಹಿಟ್ಟನ್ನು ಬೆರೆಸಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ನಂತರ ಅದಕ್ಕೆ ಸ್ವಲ್ಪ ಪ್ರಮಾಣದಲ್ಲಿ ನೀರು ಸ್ವಲ್ಪ ಪ್ರಮಾಣದಲ್ಲಿ ಹಾಲನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಕಲಸಿ ನಂತರ ಅರಿಶಿನದ ಉಂಡೆಯನ್ನು ಗೋಳಾಕಾರದ ರೂಪದಲ್ಲಿ ತಯಾರಿಸಿಟ್ಟುಕೊಳ್ಳಬೇಕು ನಂತರ ಗೌರಿ ದೇವಿಗೆ ಅಲಂಕಾರಗಳನ್ನು ಮಾಡಿ ಮುಡಿಗೆ ಹೂವನ್ನು ಮುಡಿಸಿ ಪೂಜೆಯನ್ನು ಮಾಡಬೇಕು ನೈವೇದ್ಯಕ್ಕೆ ಮೊಸರನ್ನ ಶಾಲ್ಯಾನ್ನ ಚಿತ್ರಾನ್ನ ತೊವೆಯನ್ನ ತುಪ್ಪದನ್ನ ಹಣ್ಣು ಕಾಯಿ ಮೋದಕ ಕರಿಗಡುಬು ಪಂಚ ಕಜಾಯವನ್ನು ತಯಾರಿಸಿಟ್ಟುಕೊಳ್ಳಬೇಕು ಶ್ರೀಮಂಗಳ ಗೌರಿ ಬಾಗಿಲ ತಯಾರಿಸುವ ವಿಧಾನ ಬಿಲಿನ ಹೊಸ ಮೊರಕ್ಕೆ ಅರಿಶಿನ ಹಚ್ಚಿ ಅದರಲ್ಲಿ ಹರಿದ್ರ ಕುಂಕುಮ ಸಿಂಧೂರ ಬಳೆ ಬಿಚ್ಚೋಲೆ ಅಕ್ಕಿ ಬೇಳೆಕಾಳುಗಳು ತೆಂಗಿನಕಾಯಿ ಬೆಲ್ಲ ರವಿಕೆಕಣ ತಾಂಬೂಲ ದಕ್ಷಿಣೆಗಳನ್ನು ಇಟ್ಟು ಮತ್ತೊಂದು ಮೊರವನ್ನು ಅದರ ಮೇಲೆ ಮುಚ್ಚಿದರೆ ಗೌರಿಬಾಗಿ ಬಾಗಿಲ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ ಶುಭಮಸ್ತು ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ನಮಃ ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ವ್ರತ ಗಮನಿಸತಕ್ಕಂತಹ ವಿಷಯಗಳು ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ವ್ರತವನ್ನು ಮಾಡತಕ್ಕವರು ಹಸಿದಾರವನ್ನು ಎಳೆಯನ್ನಾಗಿ ಮಾಡಿ ಉಪಯೋಗಿಸಬೇಕು ಅರಿಶಿನ ಹಚ್ಚಿ ವದ್ದೆ ಮಾಡಿದ ಮೇಲೆ ದಾರವನ್ನು ವೀಳೆದೆಲೆಯಲ್ಲಿ ಪೂಜಿಸಿ ನಂತರ ಧರಿಸಬೇಕು ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ವ್ರತವನ್ನು ಮದುವೆಯಾದ ಗೃಹಿಣಿಯರು ಐದು ವರ್ಷಗಳ ಪರ್ಯಂತ ತಪ್ಪದೇ ಆಚರಿಸಬೇಕು ಐದನೇ ವರ್ಷದಲ್ಲಿ ವ್ರತವನ್ನು ಪೂರೈಸಿದ ನಂತರ ಸುಮಂಗಲಿಯು ತನ್ನ ತಾಯಿಗೆ ಯಥಾಶಕ್ತಿ ಸೀರೆ ರವಿಕೆ ಅರಿಶಿಣ ಕುಂಕುಮ ತಾಂಬೂಲ ಮತ್ತು ಮರದ ಬಾಗಿಲವನ್ನು ಕೊಟ್ಟು ವ್ರತವನ್ನು ಸಮಾಪ್ತಿಗೊಳಿಸತಕ್ಕದು ಶ್ರೀ ಮಂಗಳ ಗೌರಿಯ ಪ್ರತಿಮೆ ಹಿರ್ತಾಳೆಯದ್ದಾಗಲಿ ಪಂಚಲೋಹದ್ದಾಗಲಿ ಇಲ್ಲವೇ दले अदके नित्यपूज्युधिष्ठिर उवाच व्रतं मङ्गलगौर्यास्तु सौमङ्गल्यप्रवर्धनम् स्त्रीकर्तव्यमनुब्रूहि पुण्यं सोद्यासनं हरे श्रीकृष्ण उवाच वदामि व्रतराजस्य स्त्रीभिः कर्तव्यमुत्तमम् श्रावणी भौमवारेषु चतुर्षु व्रतमाचरेत् प्रातरुत्थाय स्नात्वा च सङ्कल्प्यव्रतमुत्तमम् दीपं महान्तम् प्रज्वाल्य पूजयेत् सर्वमङ्गला पूजाविधिः आगमार्तान्तु देवानां गमनार्तान्तु रक्षसाम् कुर्वे खण्डारवं तत्र देवताहानलाञ्छनम् घण्टानो ध्याननं शुशुक्लां शशिबरणं चतुर्भुजम् प्रसन्नवदनम् ध्याये सर्वविघ्नोपशान्तये सङ्कल्प शुभे शोभने मुहूर्ते आद्यब्रह्मणः द्वितीयप्रहरार्थे श्वेतवराहकल्पे वैवस्वतमन्मन्तरे कलियुगे प्रथमपादे भरतवर्षे भरतखण्डे जम्बूद्वीपे दण्डकारण्ये गोदावर्यः दक्षिणे तीरे शालिवाहनशिखे बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमाने व्यवहारिके चान्द्रमानेन प्रभवादिशश्च संवत्सराणाम् मध्ये संवत्सरे आयने ऋतो मासे पक्षे तिथो वासरयुक्तायाम् शुभनक्षत्रशुभयोगशुभकरण एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं धर्मार्थकाममोक्षतुर्विधफलपुरुषार्थसिद्ध्यर्थं श्रीमङ्गलदेवता ಮುಧಿಶ್ಯ ಮಂಗಳ ಗೌರಿ ದೇವತಾ ಪ್ರೀತ್ಯರ್ಥ ಮಂಗಳ ಗೌರಿ ಪೂಜಾ ಕರಿಷ್ಯೇ ಕಳಶಕ್ಕೆ ಮೂರು ಕಡೆ ಗಂಧವನನ್ನು ಇಟ್ಟು ಅಕ್ಷತೆಯನ್ನು ಗಂಧದ ಬೋಟಿನ ಮೇಲೆ ಇಟ್ಟು ಕಳಶದಲ್ಲಿ ಪುಷ್ಪವನ್ನು ಹಾಕಿ ಕೈಯನ್ನು ಮುಚ್ಚಿಕೊಳ್ಳಬೇಕು ಕಳಶ ಪೂಜಾ कणशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रिता मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृतः कुक्षौ तु सागरः सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदोऽथ यजुर्वेद सामवेदो अथर्वणः अङ्गैश्च सहितः सर्वे कलशाम्बुसमाश्रितः आयान्तु देवपूजार्थं दुरितक्षयकारकः गङ्गे चायमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकाव्यजलेस्मिन् सन्निधिं कुरु आपो व सर्वं सर्वम् विश्वभूतानाप्यः प्राणावा अपहा पशव अपो नमापो मृतमापसम्राडापो विराडपा स्वराडा पश्चान्दां श्याम्बो ज्योतिगं श्याम्बो यजुक्षाम्ब सत्यमाना सर्वा देवता आपो बुभ्रुवः सुवरापौ कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष प्रोक्षयेत् ಕಳಶದಲ್ಲಿರುವ ನೀರನ್ನು ತೆಗೆದುಕೊಂಡು ದೇವರ ಮೇಲೆಯೂ ಪೂಜಾ ದ್ರವ್ಯಗಳ ಮೇಲೆಯೂ ತನ್ನ ಮೇಲೂ ಪ್ರೋಕ್ಷಣೆಯನ್ನು ಮಾಡಿಕೊಳ್ಳಬೇಕು ಗಣಾಧಿಪತಿ ಪೂಜಾ ಗಣಾನಾತ್ವ ಗಣಪತಿ ಗಂ ಹವಾಮಹೇ ಕವಿಂ ಕವೀನಾಮುಪಶ್ರವಸ್ತಮ್ ಜ್ಯೇಷ್ಠ ರಾಜಂ ಬ್ರಹ್ಮಣಾಂ ಬ್ರಹ್ಮಣಸ್ಪತ ಆನ ಶೃಣ್ವನ್ನು ಸಾಧನಂ महागणपतिं ध्यायामि ॐ महागणाधिपतये नमः आसनं समर्पयामि ॐ महागणाधिपतये नमः अर्घ्यं समर्पयामि ॐ महागणाधिपतये नमः पाद्यं समर्पयामि ॐ महागणाधिपतये नमः आचमनीयं समर्पयामि ॐ महागणाधिपतये नमः औपचारिकस्नानं समर्पयामि ॐ महागणाधिपतये नमः स्नानानन्तरम् आचमनीयं समर्पयामि महागणाधिपतये नमः वस्त्रार्थम् अक्षतान् समर्पयामि ॐ महागणाधिपतये नमः यज्ञोपवीतार्थम् अक्षतान् समर्पयामि ॐ महागणाधिपतये नमः गन्धान् धारयामि गन्धसोपरि अलङ्कारार्थम् अक्षतान् समर्पयामि पुष्पं पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकर्णाय नमः ॐ विघ्नराजाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ भालचन्द्राय नमः ॐ कुमारगुर्वे नमः ॐ ईश्वरपुत्राय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ महागणाधिपतये नमः नानाविधपरिमळपत्रपुष्पाणि समर्पयामि धूपार्थम् अक्षतान् समर्पयामि श्रीमन्महागणाधिपतये नमः दीपार्थम् अक्षतान् समर्पयामि भुवसु या याद्देवसवितः प्रसुवा सत्यं त्वर्तेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ ब्रह्मणे स्वाहा ॐ ब्रह्मणे कल्पते ॐ महागणाधिपतये नमः समर्पयामि ॐ महागणाधिपतये नमः मध्यमध्ये पानीयं समर्पयामि ॐ महागणाधिपतये नमः ताम्बूलं समर्पयामि ॐ महागणाधिपतये नमः नीराञ्जनं समर्पयामि नीराञ्जनानन्तरम् आचमनीयं समर्पयामि वक्रतुण्डमहाकायकोटिसूर्यसमप्रभा अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ महागणाधिपतये नमः मन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणनमस्कारं समर्पयामि सर्वोपचारपूजां समर्पयामि यस्य स्मयात्या च नामोऽज्ञातपः पूजा क्रियादिषु न्यूनम् सम्पूर्णताम् याति सद्यो वन्दे तमच्युतम् मन्त्रहीनं क्रियाहीनम् भक्तिहीनम् गणाधिपः एत्पूजितं मया देव परिपूर्णतदस्तुमे अनयाशोडशोपचारपूजया भगवान् सर्वआत्मकः श्रीमहागणाधिपतेहि सुप्रसन्नो वरदो भवतु ಎಂದು ಹೇಳಿ ಹೂವು ಅಕ್ಷತೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ನೀರು ಹಾಕಿ ಬಿಡತಕ್ಕದ್ದು गणाधिपति प्रसादं शिरसा गृह्णामि ध श्रीमङ्गलगौरी पूजाविधि पुष्पाक्षतान् गृहीत्वा अथ ध्यानम् नीललोहितताटङ्क हरिद्राकुङ्कुमादिषु ताम्बूलपुष्पगन्धेषु दर्पणे कचशोधक सिन्धूरेकज्जलैर्वस्त्रे कङ्कसौदौ फलादिषु ज्वालायाम् घृतदीपस्य मङ्गलद्रव्यभाजनी शुभकायेषु सन्तोषनित्यलीलाविलासिनी सम्पूर्णचन्द्रवदनां सर्वज्ञां शिवसुन्दरीं वराभयाङ्करां भोजां पाशाङ्कुशकरोज्ज्वलां सावित्रीं सदया देवी सर्वमङ्गलदेवतां बालां नोढ्यां सम्पूज्यां मङ्गलद्रव्यवासिनी सर्वालङ्कारसम्पूर्णां भावयेत्सर्वमङ्गला ऐं ह्रीं क्लीं नमः सर्वमङ्गलाय मङ्गलगौर्यै नमः ध्यानम् अत्रागच्छ महादेवी सर्वलोकसुखप्रदे यावद्व्रतमहङ् कुर्वे पुत्रपौत्राभिवृद्धये प्राणप्रतिष्ठे अस्य श्रीमङ्गलगौरीदेवताम् उद्दिश्य कर्तव्ये श्रीमङ्गलगौरीदेवता प्राणप्रतिष्ठापनमहामन्त्रस्य ब्रह्मविष्णुमहेश्वर रोग्यजोसामथर्वाणि छन्दासि प्राणशक्तिः परदेवता रां बीजं ह्रीं शक्तिः ह्रूं कीलकम् मम इष्टकाम्यार्थसिद्ध्यर्थे श्रीमङ्गलगौरी प्राणप्रतिष्ठा जपे विनियोगः करन्यासा राम अनुगुष्ठा नमः रेम तर्जनी नमः रोम अध्यमा नमः रेम अनामिका नमः राम कनिष्ठिका नमः हरकरतलकरत प्रोष्ठा नमः अंगन्यासा राम हृदयाय नमः ह्रीं शिरसे स्वा ह्रों शिकाय वषट् ह्रीं कवचाय नमः ह्रों नेत्रत्रयाय वषट् हर अस्त्राय फट् भूर्ववस्सुवरोमिति ध्यानं श्लोक रक्ताम्बोधिस् तपोतोल्लसदरुणसरोजाधिरूढा कराब्जे पाशं कोदण्डमीक्षुद्भव मणिगणमप्यङ्कुशं पञ्चबाणान् बिभ्राणसृखपालं त्रिनयनलसिता पीनवक्षोरुहाढ्या दीवी बालार्कवर्णा भवतु सुखकरी प्राणशक्ति पराह्ना ह्रां ह्रीं क्रों यालावशेष हो ॐ प्राणा मम श्री श्रीमङ्गलगौर्या जिह्वा मम जिह्वा वाग्मनः श्रोत्रा जिह्वाघ्राणे उच्छ्वास्वरूपेण बहिरागत्य अस्मिन् बिम्बे अस्मिन् कलशे अस्यां प्रतिमायां सुखेन तिष्ठन्तु स्वाहा मनन्द्रा असुनीते पुनरस्मासु चक्षुः पुनः प्राणमिहीनो देहि भोगम् जोपशेमसूर्यमुच्छरन्तं मनुमती मृडयानस्वस्ति अमृतं वै प्राणाम् अमृतमापः प्राणानेव यथास्थानमुपहयेत् आवाहिता भव स्थापिता भव सुप्रसन्ना भव वरदा भव अवकुण्ठिता भव मम सर्वाभीष्टफलप्रदा भव मन्त्र आत्वा हवन्तु हरयस्य चेतश्वतैरश्वसहकेतुमद्भिः वाताजवैर्बलवर्भिन्ननोज वै रायाहि शीघ्रम् ಮಮಹಾವ್ಯೋ ಈ ಮಂತ್ರವನ್ನು ಹೇಳಿ ಹೂವು ಅಕ್ಷತೆಯನ್ನು ಶ್ರೀ ಮಂಗಳ ಗೌರಿ ಪ್ರತಿಮೆಯ ಮೇಲಿಟ್ಟು ಕರವನ್ನು ಬಿಂಬದ ಮೇಲಿಡಬೇಕು ವೇದನಂ ವೇದಿಯತ್ ಇಲ್ಲಿ ಪ್ರಾಣ ಪ್ರತಿಷ್ಠಾಪನಾ दिव्यम् दिव्यं रत्नमाणिक्यशोभितम् मया कृतम् गृहाण त्वाम् गौरी कौमारिवल्लभे आसनम् गन्धपुष्पाकतैर्युक्तम् पाद्यं सम्पादितम् मया त्वं गृहाणदया सिन्धो गौरी मङ्गलदेवता अर्घ्यम् कौमारवल्लभे देवी कुर्वाचमनमम्बिके निरन्तमहं वन्दे चरणौ तव पार्वती आचमम् पयोदलि घृतम् चैव मधुशर्करयासमम् पञ्चामृतेन स्नापनं कारये शिवप्रिये पञ्चामृतस्नानम् स्नापयामि सुरश्रेष्ठे त्वां पुत्रादिफलप्रदं शुद्धोदकस्नानं। वस्त्रं च सोमदैवत्यं लज्जायास्तु निवारणीम् मया समर्पितं भक्त्या गृहाण परमेश्वरी वस्त्रम् कञ्चुकीमुपवस्त्रम् च नानारत्ने समन्वितम् गृहाणरत्वम् मया दत्तं जगदीश्वरि पार्वती कञ्चुकं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्रयम्बके देवी नारायणि नमो स्तुते हरिद्राकुङ्कुमचूर्णं कुङ्कुमागर्पोरकस्तूरिचनन्दनादिकं विलेपनं महादेवी गन्धं स्वीकुरु शाकरी सिञ्चिता घेन हरिद्रा तद्रताक्षता परालङ्कारणार्थाय प्रदत्तं सर्वमङ्गले अक्षताकिरीटारकेयूरकङ्कणादिविभूषणे अलङ्कारो मिलित्वाम् भक्त्या सर्वालङ्कारकारिणी आभरणानि माल्यानि सुगन्धीनि मालित्यादि पुष्पाणि प्रतिगृह्यतां पुष्पाणि अधाङ्गपूजा ॐ उमाय नमः पादौ पूजयामि ॐ गौर्यै नमः जङ्घे पूजयामि ॐ पार्वत्यै नमः जानुनी पूजयामि ॐ जगन्माते नमः ऊरुन् पूजयामि ॐ जगत्प्रतिष्ठाय नमः कटिं पूजयामि ॐ मूलप्रकृत्यै नमः नाभिं पूजयामि ॐ अम्बिकाय नमः उदरं पूजयामि ॐ अन्नपूर्णाय नमः स्तनं पूजयामि ॐ शिवसुन्दर्यै नमः वक्षौ पूजयामि ॐ महाबलाय नमः बाहोन् पूजयामि वरप्रदाय नमः हस्तान् पूजयामि ॐ कम्बुकण्ठे नमः कण्ठं पूजयामि ॐ ब्रह्मवेद्याय नमः जिह्वां पूजयामि ॐ शाङ्कर्यै नमः मुखं पूजयामि ॐ शिवाय नमः नेत्रे पूजयामि रुद्राण्यै नमः कर्णौ पूजयामि सर्वमङ्गलाय नमः ललाटं पूजयामि सर्वेश्वर्यै नमः पूजयामि ॐ मङ्गलगौर्यै नमः सर्वाङ्गानि पूजयामि